ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। अथ पञ्चमाध्यायस्य द्वितीयः पादः। धान्यानां भवने क्षेत्रे खञ्। धान्यानां भवने क्षेत्रे खञ्। धान्यानां भवने क्षेत्रे खञ्। व्रीहिशाल्योर्ढक्। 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 यवयवकषष्टिकाद्यत्। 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 विभाषातिलमाशो मा भङ्गाणुभ्यः। विभाषातिलमाशो मा भङ्गाणुभ्यः। विभाषातिलमाशो मा भङ्गाणुभ्यः। सर्वचर्मणः कृतः खखञौ। सर्वचर्मणः कृतः खखञौ। सर्वचर्मणः कृतः खखञौ। यथा मुखसम्मुखस्य दर्शनः खः। यथा मुखसम्मुखस्य दर्शनः खः। यथा मुखसम्मुखस्य दर्शनः कः। तत्सर्वादेव पत्यङ्गकर्मपत्रपात्रं व्याप्नोति। तत्सर्वादेव पत्यङ्गकर्मपत्रपात्रं व्याप्नोति। तत्सर्वादेव पत्यङ्गकर्मपत्रपात्रं व्याप्नोति। आप्रपदं प्राप्नोति। आप्रपदं प्राप्नोति। आप्रपदं प्राप्नोति। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु। परोवरपरं परपुत्रपौत्रमनुभवति। परोवरपरं परपुत्रपौत्रमनुभवति। परोवरपरं परपुत्रपौत्रमनुभवति। अवारपारात्यन्तानुकामं गामी। अवारपारात्यन्तानुकामं गामी। अवारपारात्यन्तानुकामं गामी। समां समां विजायते। समां समां विजायते। समां समां विजायते। अध्यश्विनावष्टब्धे। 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 आगवीनः। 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 अनुग्वलङ्गामी। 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 अध्वनो यत्खौ। अध्वनो यत्खौ। अध्वनो यत्खौ। अभ्यमित्राच्छ। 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 गोष्ठात्खञ्भूतपूर्वे। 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 अश्वस्यैकाः गमः। अश्वस्यैकाः गमः। अश्वस्यैकाः गमः।
शालीनकौपीने अधृष्टाकार्ययोः शालीनकौपीने अधृष्टाकार्ययोः शालीनकौपीने अधृष्टाकार्ययोः व्रातेन जीवतीं व्रातेन जीवतीं व्रातेन जीवतीं साप्तपदीनं सख्यं साप्तपदीनं सख्यं साप्तपदीनं सख्यं हैय्यङ्गवीनं संज्ञायां हैय्यङ्गवीनं संज्ञायां हैय्यङ्गवीनं संज्ञायां तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ पक्षात्तिः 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 तेन वित्तश्चुञ्चुप्चणपौ तेन वित्तश्चुञ्चुप्चणपौ तेन वित्तश्चुञ्चुप्चणपौ विनङ्भ्यां नानाज्ञौ न सह विनङ्भ्यां नानाज्ञौ न सह विनङ्भ्यां नानाज्ञौ न सह वेश्यालच्छङ्कटचौ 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 सम्प्रोदश्च कटच् सम्प्रोदश्च कटच् सम्प्रोदश्च कटच् अवात्कुटारच्च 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 न ते नासिकायाः संज्ञायां टीटञ्जनाटज्भ्रटचः न ते नासिकायाः संज्ञायां टीटञ्जनाटज्भ्रटचः न ते नासिकायाः संज्ञायां टीटञ्जनाटज्भ्रटचः निर्बिडज्बिरीसचौ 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 इनच्पिटच्छिकचिच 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 उपादिभ्यां त्यकन्नासन्नारूढयोः उपादिभ्यां त्यकन्नासन्नारूढयोः उपादिभ्यां त्यकन्नासन्नारूढयोः कर्मणि घटोठच् कर्मणि घटोठच् कर्मणि घटोठच् तदस्य सञ्जातं तारकादिभ्य इतच् तदस्य सञ्जातं तारकादिभ्य इतच् तदस्य सञ्जातं तारकादिभ्य इतच् प्रमाणे द्वयसज्दघ्नञ्मात्रचः प्रमाणे द्वयसज्दघ्नञ्मात्रचः प्रमाणे द्वयसज्दघ्नञ्मात्रचः पुरुषहस्तिभ्यामञ्च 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 यत्तदेतेभ्यः परिमाणेवतुप् यत्तदेतेभ्यः परिमाणेवतुप् यत्तदेतेभ्यः परिमाणेवतुप् किमिदम्भ्यां वोघः किमिदम्भ्यां वोघः
किमिदम्भ्यां वोघः किमसङ्ख्यापरिमाणेडति च किमसङ्ख्यापरिमाणेडति च किमसङ्ख्यापरिमाणेडति च सङ्ख्याया अवयवेतयप् सङ्ख्याया अवयवेतयप् सङ्ख्याया अवयवेतयप् द्वित्रिभ्यां तयस्यायज्वां द्वित्रिभ्यां तयस्यायज्वां द्वित्रिभ्यां तयस्यायज्वाम् उभादुदातो नित्यम् उभादुदातो नित्यम् उभादुदातो नित्यम् तदस्मिन्नधिकमिति दशान्ताड्डः तदस्मिन्नधिकमिति दशान्ताड्डः तदस्मिन्नधिकमिति दशान्ताड्डः शदन्तविंशतेश्च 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 सङ्ख्याया गुणस्य निमाने मयट् सङ्ख्याया गुणस्य निमाने मयट् सङ्ख्याया गुणस्य निमाने मयट् तस्य पूरणे डट् तस्य पूरणे डट् तस्य पूरणे डट् नान्तादसङ्ख्यादेर्मट् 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 थट् छन्दसीं थट् छन्दसीं थट् छन्दसीं षट्कतिकतिपयचतुरां थुक् षट्कतिकतिपयचतुरां थुक् षट्कतिकतिपयचतुरां थुक् बहुपूगगणसङ्घस्य तिथुक् बहुपूगगणसङ्घस्य तिथुक् बहुपूगगणसङ्घस्य तिथुक् वतोरिथुक् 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 द्वेस्तीयः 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 त्रेस्सम्प्रसारणं च त्रेस्सम्प्रसारणं च त्रेस्सम्प्रसारणं च विंशत्यादिभ्यस्तमडन्यतरस्यां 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 नित्यं शतादिमासार्धमाससंवत्सराच्च नित्यं शतादिमासार्धमाससंवत्सराच्च नित्यं शतादिमासार्धमाससंवत्सराच्च षष्ट्यादेश्चासङ्ख्यादेः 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 मतौच्छसूक्तसाम्नोः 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 अध्यायानुवाकयोर्लुक् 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 विमुक्तादिभ्योऽण् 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 गोषदादिभ्यो गुन् गोषदादिभ्यो गुन् गोषदादिभ्यो गुन् तत्र कुशलः पथः तत्र कुशलः पथः
तत्र कुशलः पथः आकर्षादिभ्यः कन् आकर्षादिभ्यः कन् आकर्षादिभ्यः कन् धनहिरण्यात् कामे धनहिरण्यात् कामे धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते स्वाङ्गेभ्यः प्रसिते स्वाङ्गेभ्यः प्रसिते उदराट्टघाद्यूनि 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 सस्येन परिजातः सस्येन परिजातः सस्येन परिजातः अंशंहारी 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 तन्त्रादचिरापहृते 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 ब्राह्मणकोष्णिके संज्ञायां ब्राह्मणकोष्णिके संज्ञायां ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणीं शीतोष्णाभ्यां कारिणीं शीतोष्णाभ्यां कारिणीं अधिकम् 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 अनुकाभिकाभीकः कमिता अनुकाभिकाभीकः कमिता अनुकाभिकाभीकः कमिता पार्श्वेनान्विच्छति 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 अयशूलदण्डाजिनाभ्यां ठक्ठञौ अयशूलदण्डाजिनाभ्यां ठक्ठञौ अयशूलदण्डाजिनाभ्यां ठक्ठञौ तावतिथं ग्रहणमिति लुग्वा तावतिथं ग्रहणमिति लुग्वा तावतिथं ग्रहणमिति लुग्वा स येषां ग्रामणीः स येषां ग्रामणीः स येषां ग्रामणीः शृङ्खलमस्य बन्धनं करभे शृङ्खलमस्य बन्धनं करभे शृङ्खलमस्य बन्धनं करभे उत्कवुन्मनाः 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 कालप्रयोजनाद्रोगे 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 तदस्मिन्नन्नं प्राये संज्ञायाम् तदस्मिन्नन्नं प्राये संज्ञायाम् तदस्मिन्नन्नं प्राये संज्ञायाम् कुल्माषादन्य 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 श्रोत्रियंश्छन्दोधीते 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 श्राद्धमनेन भुक्तमिनिठनौ श्राद्धमनेन भुक्तमिनिठनौ श्राद्धमनेन भुक्तमिनिठनौ पूर्वादिनिः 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 सपूर्वाच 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 इष्टादिभ्यश्च
इष्टादिभ्यश्च इष्टादिभ्यश्च छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरीं छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरीं छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरीम् अनुपद्यन्वेष्टाम् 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 साक्षाद्द्रष्टरिसंज्ञायाम् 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 क्षेत्रियच् परक्षेत्रे चिकित्स्यः क्षेत्रियच् परक्षेत्रे चिकित्स्यः क्षेत्रियच् परक्षेत्रे चिकित्स्यः इन्द्रियमिन्द्रलिङ्गमिन्द्रसृष्टमिन्द्रजुष्टमिन्द्रदत्तमिति वा इन्द्रियमिन्द्रलिङ्गमिन्द्रदृष्टमिन्द्रसृष्टमिन्द्रजुष्टमिन्द्रदत्तमिति वा इन्द्रियमिन्द्रलिङ्गमिन्द्रदृष्टमिन्द्रसृष्टमिन्द्रजुष्टमिन्द्रदत्तमिति वा तदस्यास्त्यस्मिन्निति मतुप् तदस्यास्त्यस्मिन्निति मतुप् तदस्यास्त्यस्मिन्निति मतुप् रसादिभ्यश्च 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 प्राणिस्थादातोलजन्यतरस्याम् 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 सिद्ध्मादिभ्यश्च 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 वत्सांसाभ्यां कामबलीं वत्सांसाभ्यां कामबलीं वत्सांसाभ्यां कामबलीं फेनादिलच्च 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 लोमादिपामादिपिच्छादिभ्यः शनेलचः लोमादिपामादिपिच्छादिभ्यः शनेलचः लोमादिपामादिपिच्छादिभ्यः शनेलचः प्रज्ञाश्रद्धार्चाभ्यो नः प्रज्ञाश्रद्धार्चाभ्यो नः प्रज्ञाश्रद्धार्चाभ्यो नः तपःसहस्राभ्यां विनीनि तपःसहस्राभ्यां विनीनि तपःसहस्राभ्यां विनीनि अञ्च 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 सिकताशर्कराभ्यां च सिकताशर्कराभ्यां च सिकताशर्कराभ्यां च देशे लुबिलचौ च देशे लुबिलचौ च देशे लुबिलचौ च दन्तवुन्नतवुरच् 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 ऊषसुषिमुष्कमधोरः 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 द्युद्रुभ्यां महः द्युद्रुभ्यां महः द्युद्रुभ्यां महः केशाद्वोन्यतरस्यां
केशाद्वोन्यतरस्याम् केशाद्वोन्यतरस्याम् गाण्ड्यजगात्संज्ञायाम् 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 काण्डाण्डादीरन्नीरचौ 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 रजः कृष्यासुतिपरिषदो वलच् रजः कृष्यासुतिपरिषदो वलच् रजः कृष्यासुतिपरिषदो वलच् दन्तशिखात्संज्ञायाम् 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 ज्योत्स्नातमिस्राशृङ्गिनोजस्विन्नूर्जस्वलगोमिन्मलिनमलीमसाहाम् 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 अत इनिठनौ अत इनिठनौ अत इनिठनौ व्रीह्यादिभ्यश्च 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 तुन्दादिभ्य इलच्च तुन्दादिभ्य इलच्च तुन्दादिभ्य इलच्च एकगोपूर्वाढ्यनित्यम् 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 शतसहस्रान्ताच्च निष्कात् शतसहस्रान्ताच्च निष्कात् शतसहस्रान्ताच्च निष्कात् रूपादाहतप्रशंसयोरप् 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 अस्मायामेधास्रजो विनिः अस्मायामेधास्रजो विनिः अस्मायामेधास्रजो विनिः बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि ऊर्णायायुस् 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 वाचोऽग्निः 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 आलजाटचौ बहुभाषिणी आलजाटचौ बहुभाषिणी आलजाटचौ बहुभाषिणी स्वामिन्नैश्वर्ये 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 अर्ष आदिभ्योच् अर्ष आदिभ्योच् अर्ष आदिभ्योच् द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः वातातिसाराभ्यां कुक्ष वातातिसाराभ्यां कुक्ष वातातिसाराभ्यां कुक्ष वयसि पूरणात् वयसि पूरणात् वयसि पूरणात् सुखादिभ्यश्च
सुखादिभ्यश्च सुखादिभ्यश्च धर्मशीलवर्णान्ताच्च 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 हस्ताज्जातौ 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 वर्णाद् ब्रह्मचारिणी वर्णाद् ब्रह्मचारिणी वर्णाद् ब्रह्मचारिणी पुष्करादिभ्यो देशे पुष्करादिभ्यो देशे पुष्करादिभ्यो देशे बलादिभ्यो मतुबन्यतरस्याम् बलादिभ्यो मतुबन्यतरस्याम् बलादिभ्यो मतुबन्यतरस्याम् संयायां मन्माभ्यां संयायां मन्माभ्यां संयायां मन्माभ्यां कंशम्भ्यां बभयुस्तितुतयसः कंशम्भ्यां बभयुस्तितुतयसः कंशम्भ्यां बभयुस्तितुतयसः तुन्दिवलिवटेर्भः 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 अहं शुभमूर्युस् अहं शुभमूर्युस् अहं शुभमूर्युस् इति अष्टाध्यायी सूत्रपाठे पञ्चमाध्यायस्य द्वितीयः पादः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे